in this point.
chant it again. Drabe andasaspade darindram neelalohita esham purushanam esham pashunam mavirmano mohesham kinjanamamata yare rudra shiva dhanush shiva vishvaha vejati shiva rudrasya vejati dayano mridajivase imagum jatavase kapardine यदारश्रमशस्तिपदे चतुष्पदे विश्वं दुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रो तनोमयस्विदिक्षयद्वीराय नमसा विधेमते यश्चं त्रयोश्चमनुरायते पिता तदस्यामतवरुद्रप्रणीतो मानो महन्तमुदमानो अद्भगं मानौक्षं तमुदमानौक्षितम् मानो बधिर्वितरं मोदमादरं प्रियामानस्तनुगोरुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रवामितो बधिर्हविष्मं दो नमसा विधेमते आराध्ये गोग्नौ तपूरुषष्णे जयद्वीराय संस्नमस्मेरे अस्तु रक्षाजनो अधिजदेव ब्रूह्यदाजनश्चर्म यच्छद्विवर्हाः रक्षाजनो अधिजदेव ब्रूह्यदाजनश्चर्म यच्छद्विवर्हाः स्तुहि श्रुतम् स्तुहि श्रुतम् गर्तसदं स्तुहि श्रुतं गर्तसदं स्तुहि श्रुतं गर्तसदं युवानं स्तुहि श्रुतं गर्तसदं युवानं गर्तसदं युवानं स्तुहि श्रुतं गर्तसदं युवानं मृगन्न भीममुप हत्नुमुग्रं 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 मृडाचरित्रे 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 रुद्रस्तवानो रुद्रस्तवानो मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन् अन्यन्ते अस्मिन् अन्यन्ते अस्मिन्
मृडादरिद्रे रुद्रस् स्तवानो मृडादरिद्रे रुद्रस्तवानो अन्यन्ते अस्मन् अन्यन्ते अस्मिन् अन्यन्ते अस्मन् दिवबन्धु सेनाः दिवबन्धु सेनाः दिवबन्धु सेनाः अन्यन्ते अस्मन् दिवबन्धु सेनाः अस्मन् दिवबन्धु सेना अन्यन्ते अस्मन् दिवबन्धु सेनाः मृडादरिद्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः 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 परिणो रुद्रस्य परिणो रुद्रस्य एतिर्वृणक्तु परिणो रुद्रस्य एतिर्वृणक्तु परिणो रुद्रस्य एतिर्वृणक्तु परिणो रुद्रस्य एतिर्वृणक्तु परिद्वेषस्य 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 परिणो रुद्रस्य एतिर्वृणक्तु परिद्वेषस्य परिणो रुद्रस्य एतिर्वृणक्तु परिद्वेषस्य परिणो रुद्रस्य एतिर्वृणक्तु परिद्वेषस्य दुर्मतिरघायोः दुर्मतिरघायोः परिणो रुद्रस्य एतिर्वृणक्तु परिणो रुद्रस्य एतिर्वृणक्तु परिद्वेषस्य दुर्मतिरघायोः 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 परिणो रुद्रस्य एतिर्वृणक्तु परिद्वेषस्य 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 दुर्मतिरघायोः स्तुहि together स्तुहि दुर्गं गर्दसदैवानं मृगन्नवेमोपहत्तुमुग्रं मृडादरिद्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः परिणो रुद्रस्य एतिर्वृणक्तु परिद्वेषस्य दुर्मतिरघायोः स्तुहि दुर्गं गर्दसदैवानं मृगन्नवेमोपहत्तुमुग्रं मृडादरिद्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः परिणो
परिणो रुद्रस्य हेतुर्वृणक्तु परिवेशस्य दुर्मतिरकायो अवस्थिरा मघवत् व्यस्तनुष्वमीद्वस् तोका व्यस्तनुष्वमीद्वस्तोका अवस्थिरा मघवद्व्यस्तनुष्व अवस्थिरा मघवद्व्यस्तनुष्व मीद्वस्तोका यतनयाय प्रदय यतनयाय प्रदय यतनयाय प्रदय भोगा यतनयाय प्रदय भोगा यतनयाय यस्तनुष्वमीद्वस्तोका यतनयाय प्रदय यस्तनुष्वमीद्वस्तोका यतनयाय प्रदय यस्तनुष्वमीद्वस्तोका यतनयाय प्रदय यस्तनुष्वमीद्वस्तोका यतनयाय प्रदय अवस्थिरा मघवद्यस्तनुष्वमीद्वस्तोका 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 यतनयाय प्रदय मेडुष्टमा शिवतम शिवो मेडुष्टम शिवतम शिवो मेडुष्टम शिवतम शिवो मेडुष्टम शिवतम शिवो न सुमना भव तम शिवतम शिवो न सुमना शिवो न सुमना भव शिवो न सुमना भव मेडुष्टम शिवतम शिवो न
परमे वृक्ष परमे वृक्ष आयुधन परमे वृक्ष आयुधन आयुधन निधाय परमे वृक्ष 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 आयुधन निधाय कृत्तिं वसाना कृत्तिं वसान आचरपिना कृत्तिं वसान आचरपिना कृत्तिं वसान आचरपिना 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 कृत्तिं वसान आचरपिना कृत्तिं वसान आचरपिना कृत्तिं वसान आचरपिना कं विप्रदागहि कं विप्रदागहि कं विप्रदागहि कं विप्रदागहि कं विप्रदागहि परमे वृक्ष आयुधन निधाय परमे वृक्ष आयुधन निधाय कृत्तिं वसान कृत्तिं वसान आचरपिना कं विप्रदागहि आचरपिना कं विप्रदागहि कृत्तिं वसान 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 आचरपिना कं विप्रदागहि परमे वृक्ष आयुधन निधाय कृत्तिं वसान आचरपिना कं विप्रदागहि परमे वृक्ष आयुधन निधाय कृत्तिं वसान आचरपिना कं विप्रदागहि परमे वृक्ष आयुधन निधाय कृत्तिं वसान आचरपिना कं विप्रदागहि परमे वृक्ष आयुधन निधाय कृत्तिं वसान आचरपिना कं विप्रदागहि. When you go to from B to H, then this Gambip, it will come like this. Gambip Pradagahi. Because to take again H, you have to close your mouth, then it will look like that. Gambip Pradagahi. परमे वृक्ष आयुधन निधाय कृत्तिं वसान आचरपिना कं विप्रदागहि परमे वृक्ष आयुधन निधाय कृत्तिं वसान आचरपिना कं विप्रदागहि परमे वृक्ष आयुधन निधाय कृत्तिं वसान आचरपिना कं विप्रदागहि परमे वृक्ष आयुधन निधाय कृत्तिं वसान आचरपिना कं विप्रदागहि परमे वृक्ष आयुधन निधाय कृत्तिं वसान आचरपिना कं विप्रदागहि आयुधन निधाय कृत्तिं वसान आचरपिना कं विप्रदागहि आराध्य गोप्नमुदपूरुषज्ञे जयद्वीराय सुम्नमस्मे रे अस्तु रक्षाजनो हरितदेव ब्रूह्यदातनश्चर्म यच्छद्दिवर्णाः स्तुहि श्रुतं कर्तसदैयुवानं मृगन्न भीममुपहत्नुमुग्रम् प्रिदाचरित्रे रुद्रस्तवानो अन्यं ते अस्मन्निव बन्धुसेनाः परिणो रुद्रस्य हेतर्वृणस्तु परिद्वेषस्य दुर्मजनघायोः
ददान आचर विनाशं विप्रदागहि अवस्थिरा भगवत्यस्तनुष्वमेकस्तोकायतनयाय मृडया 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 मेडुष्टमशिवतमशिवो नः सुमना भव मेडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्षायुधन्निधाय कृत्तिं वसान आचर विनाशं विप्रदागहि वृक्ष आयुधन्निधाय कृत्तिं वसान आचर विनाशं विप्रदागहि परमे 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 वृक्ष आयुधन्निधाय कृत्तिं वसान आचर विनाशं विप्रदा विकिरितविलो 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 हित विकिरितविलोहित विकिरितविलोहित नमस्ते विकिरितविलोहित नमस्ते विकिरितविलोहित नमस्ते अस्तु भगवः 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 रक्षाचनो अधिचदेव ब्रूह्यदा च नः शर्म यच्छद्विबर्हा आहा स्तुहि श्रुतं कर्णसदयुवानं मृगन्न भीममुपहत्तुमुग्रं मृडाचरित्रे रुद्रस्तवानो हन्यन्ते अस्मन्निव बन्धुसेनाः परिणो रुद्रस्य हेतिर्वृणत्तु परिद्वेषस्य दुर्मतिरघायोः अवस्थिरामघवद्यस्तनुष्वमेकस्तोकायतन्
सहस्रगुं यास्ते सहस्रगुं हेत यास्ते सहस्रगुं हेतयोन्य यास्ते सहस्रगुं हेतयोन्य याते सहस्रगुं हेतयोन्यमस् याते सहस्रगुं हेतयोन्यमस् याते सहस्रगुं हेतयोन्यमस्मन् याते सहस्रगुं हेतयोन्यमस्मन् याते सहस्रगुं हेतयोन्यमस्मन्निव बन्धुताः सहस्रगुं हेतयोन्यमस्मन्निव अस्मन्निव बन्धुताः योन्यमस्मन्निव बन्धुताः निव बन्धुताः अस्मन्निव बन्धुताः योन्यमस्मन्निव बन्धुताः एतयोन्यमस्मन्निव बन्धुताः एतयोन्यमस्मन्निव एतयोन्यमस्मन्निव बन्धुताः निव बन्धुताः निव बन्धुताः यास्ते सहस्रगुं हेतयोन्यमस्मन्निव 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 विकिरितविलोहित नमस्ते अस्तु भगवः विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निव बन्धुताः सहस्राणि सहस्र सहस्राणि सहस्र हा बाहुवोत्सव सहस्राणि सहस्र धापा सहस्राणि सहस्र धापा सहस्राणि सहस्र धापा ओस्तव एतयः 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 सहस्रनामाभुवोस्तव हेतयः सहस्रनामाभुवोस्तव सहस्राणि सहस्रनामाभुवोस्तव हेतयः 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 यास्ते सहस्रगुं हेतयोन्यमस्मन्निव बन्धुताः
तमस्मन्निव बन्धुदाः सहस्राणि सहस्रधा बाहुवोस्तव हेदयः बाहुवोस्तव हेदयः सहस्राणि सहस्रधा बाहुवोस्तव हेदयः सहस्रधा बाहुवोस्तव हेदयः सहस्राणि सहस्रधा बाहुवोस्तव हेदयः सहस्रधा बाहुवोस्तव ताशामीशानो
भीमो हत्तुमुग्रम् मृडाचरित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निव बन्धुसेनाः चरित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निव बन्धुसेनाः मृडाचरित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निव बन्धुसेनाः परिणो रुद्रस्य हेतर्वृणक्तु परिद्वेषस्य दुर्मतिरघायोः परिणो रुद्रस्य हेतर्वृणक्तु परिद्वेषस्य दुर्मतिरघायोः अवस्थिरामगवध्यस्तनुष्वमीकस्तोकायतनयाय मृडया अवस्थिरामगवध्यस्तनुष्वमीकस्तोकायतनयाय मृडया अवस्थिरामगवध्यस्तनुष्वमीकस्तोकायतनयाय मृडया मगवध्यस्तनुष्वमीकस्तोकायतनय मेढुष्टम शिवतम शिवो नः सुमना भव मेढुष्टम शिवतम शिवो नः सुमना मेढुष्टम शिवतम शिवो नः सुमना भव रमे वृक्षायुधन्निधाय कृत्यं वसान आचरपिनाकं विप्रदागणे रमे वृक्षायुधन्निधाय कृत्यं वसान आचरपिनाकं विप्रदा रमे वृक्षायुधन्निधाय कृत्यं वसान आचरपिनाकं विप्रदागणे वृक्षायुधन्निधाय कृत्यं वसान आचरपिनाकं विप्रदा विगिरितविलोहित नमस्ते अस्तु भगवः विगिरितविलोहित नमस्ते अस्तु विगिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रं एतयोन्यमस्मन्निव बन्धुदाः सहस्रं एतयोन्यमस्मन्निव यास्ते सहस्रं एतयोन्यमस्मन्निव बन्धुदाः सहस्राणि सहस्रधावाहो स्तवहेदयः सहस्राणि सहस्रधावाहो स्तवहेदयः ईशानो भगवत्पराचीनामुपाकृते ईशानो भगवत्पराचीनामुपाकृते भगवत्पराचीनामुपाकृते ईशानो भगवत्पराचीनामुपाकृते ईशानो भगवत्पराचीनामुखाकृते. Okay, we'll chant together. द्रावे अन्धतस्तदे दरिद्रं नीललोहिता येषां पुरुषाणां येषां पशूनां आविर्भावो येषां किञ्चनामवद या रुद्रशिवा धनुशिवा विश्वा वेजनी इवा रुद्रस्य वेजनी गयानो मृडजीवते इमाकुं रुद्राय तवदे कपर्दिने क्षयद्वीराय प्रभरामहे मदिं यदा नश्रमशद्विपदे चतुष्पदे विश्वं दुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रो तनो मयस्कृति क्षयद्वीराय नमसामि देवदे यच्छं क्षयोश्चमनुरायजे पिता प्रणीतो मानो महन्दमुदमानो हस्तकं मानौक्षन्दमुदमानौक्षितं मानो वदिष्पितरं मोदमादरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतन हेमानायुषिमानो दोषुमानो हस्तेषुरीरिषः वीरान्मानो रुद्रभामिगो वदृढविश्वन्दो नमसामि धीमते आराध्ये गोप्नौ तपोरुषज्ञे जयद्वीराय सुन्दमस्सेदे अस्तु रक्षाजनो अधिकदेव प्रोह्यदानः शर्म यच्छद्विपर्हाः
chant it what to. Yave andadaspade daridran neelalohida. Yade rudra shiva dhanush shiva vishvaha vejani. Imagum rudraya tavase kapardine kshayatviraaya prabharamahe madim. Pridano rudrotano mayaskritik kshayatviraaya tamasa vidhemade. Ano mahandamudamano arpagam mana uchchandamudamana uchidam. Manastogena nahemana ayushimano goshumano ashveshwaririjah. Aradye kognau davorujagme jayadviraya sundavasmede astu. Again. Stuhi shrutam gartadatam yuvanam mrigannavemamavahattu mugram. Parinarudrasya hetarvrinattu paridveshasya durmatirakhayoh. Venushtamashivatamashivो nasumana bhava. Vikiritavilo ida namaste astu bhagavah. Sahasrani sahasradavaho samahedayah. Grape Ejam Muruyanam Ejam Bajunam Bhavir Maromo Ejam Ginjanam Amada. Shiva Rudrasya Vejane Dvayano Mridajivade. Yadanashchavachadvipade jatushpade vishtam buddham grame asmannaraduram. Yacham jayo chamanurayaye vidaradashyamadavarudram pranito. Manavadih pidaram modamadaram riyamanastanuvordraririshah. Viran mano rudravamido vadirhavishmanto namasa vidhemade. Rakshadano arijadeva bruhyadhadana sharma yacchadvivarha. Pridajaritre rudrastavano anyande asmanyava bandhusenah. Avasthira magavadhyastarashvamitastoga yadanayaya mridaya.
रुद्रस्य वेशजीवयानो मृडवीवसे इमामुं रुद्राय तवसे कपर्दिने जयद्वीराय प्रवरामहे मदिम् यदा नश्रमशद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननापुरम् मृडानो रुद्रोतनो मयस्विदिक्षयद्वीराय नमसा विधेमते यच्छं जयोश्चमनुरायजे पिता तदुश्यामतवरुद्रप्रणीतो मानो महन्तमुदमानो अर्पकं मानौक्षन्तमुदमानौक्षितम् मानो वधिष्पितरं मोदमादरं प्रियामानस्तनुवो रुद्रदीपिता मानसोकेतनये मानहायुषिमानो गोषुमानो अश्वेश्वरीरिजा धीरात्मानो रुद्रभामितो वदेह विश्वं तो नमसा विधेमते आराध्ये गोप्नौ तपूरुषष्णे जयद्वीराय सुन्दमस्मे मे अस्तु रक्षाजनो अधिचदेव ब्रूह्यराजनः शर्म यच्छद्विपर्हाः स्तुहीन्द्रुतं गत्तसलं युवानं मृगण्डमेवमुपहत्वमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवहन्तु तेनाः परिणो रुद्रस्य हेतुर्विणस्तु परिद्वेषस्य दुर्वतिर्घायोः अवस्थिरामघवध्यस्तनुष्वमीपस्तोकायतनयाय मृडय मेढुष्टमशिवतमशिवो नः सुमना भव रमे वृक्षायुधं निधाय कृत्यं ददान आचरपिनाकं बिभ्रराजहि विकिरीतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकुण्ठेत्तयोन्यमस्मन्निवमन्तु सहस्राणि सहस्रधा वो सवहेदयः मीनानो भगवः पराचीनामुखाकृते Clear this? Shall we go ahead? रक्षाजनो अधिचदेव ब्रूह्यदा च नश्चर्म यच्छद्विपर्हाः Find out where you have problems. Here also. वरमे वृक्ष आयुधन्निधाय कृत्यं दशान आचरपिनाकं बिभ्रदागहि वरमे वृक्ष आयुधन्निधाय कृत्यं दशान आचरपिनाकं अवस्थिरा अवस्थिरा मघवध्यस्तनुष्वमीद्वस्तोकायतनयाय मृडय अवस्थिरा मघवध्यस्तनुष्वमीद्वस्तोकायतनयाय मृडय अवस्थिरा मघवध्यस्तनुष्वमीद्वस्तोकायतनयाय मृडय अवस्थिरा मघवध्यस्तनुष्वमीद्वस्तोकायतनयाय मेढुष्टमशिवतमशिवो नः सुमना भव तासामीशानो भगवः पराचीनामुखाकृते Second line. येषां पुरुषाणामेषां पशूनां माभिर्माणोमो येषां गिञ्जनाममत् I think everything is clear.
Stohi Shrutam. Stohi Shrutam Gartasatam, and sometimes Gartasatai, because you're here, M and here you're joining, so it will be joining like this. Stohi Shrutam Gartasatai, Stohi Shrutam Gartasatam, and if you take here, then it will, so I will, sometimes I chant it that way, because that is easy. Stohi Shrutam Gartasatai Yuvanam Mriganna Bhimamupahatu Mugram. Stohi Shrutam Gartasatai Yuvanam Mriganna Bhimamupahatu. You in audio you will listen both the times, so both is okay. Stohi Shrutam Gartasatai Yuvanam Mriganna Bhimamupahatu Mugram. Stohi Shrutam Gartasatai Yuvanam Mriganna Bhimamupahatu Mugram. Stohi Shrutam Gartasatai Yuvanam Mriganna Bhimamupahatu Mugram. Hridajaritre Rudrastavano Anyante Asmanniva Bandhusenaha. Eleventh mark is very important. This is the importance of 11th Anuvaka. Somebody can read it. This 11th is the most important Anuvak form from the standpoint to Samasta Loka Sukhino Bhavantu prayer. In effect, it says the very same thing, but in a very elaborate manner. The very first line tells us to cast out the violence inside of us and extend divine love to those who weeping and mourning on the face of this earth. It not only covers the entire planet with its powerful prayer, but extends its reach to the cosmic flows and etheric outer space in the second mantra itself. It addresses all minor and major functionaries and creatures, including even the ghosts and ancestors. No one is left out from its wide protective aura. The waves of non-violence, love, and peace reach out to the whole of creation in ever-widening circles and benefit even those who may not have prayed in this manner. May this prayer to Rudra be done with heart, mind, and word and deed. No calamity can befall the one who prays. Today's session. Next time we will be learning the 11th Anuvaka, but we will chant now. Sahasrani sahasraja oye rudra arivumya desha kundahasrayo jane vadanmani tanmase asmin mahattarnavendarikshe babare elagrivaje riganda
जगदीशर्णरोपासेभ्यो नमस्ते नो मृणयन्तु ते विष्णोयश्च नो देशिनं भोजं भेददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षेयमामृतात् ॐ शान्तिः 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 यश्चन्ददा मृगवो ईश्वरो वश्चन्दोऽभ्यश्चन्दानुष्यादिवेशः स चामुण्डिक्यः पुरो वाचोपनिषदिन्द्रो ज्येष्ठ इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः सदा पितृभ्यो भूर्भुवः सुवश्चन्दो नमो ब्रह्मणे धारणं दे अस्मरिनाकरणं धारयितामो यासं कर्णयो श्रुतं माजोत्रं ममावश्य ॐ स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्तिः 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 यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतामेव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि च विरिक्तानि क्षमस्वसायि